श्रीगणेशाय नमः। अथ श्रीमङ्गलस्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित्। अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्
विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतं। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च। नमो रक्षः पुरीदाह कारिणे वज्रधारिणे। जानकी हृदयत्राण कारिणे करुणात्मने। सीताविरहतप्तस्य श्रीरामस्य प्रियाय च। नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च। नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च। नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्रम्। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायः सर्वकर्मा विरोधकः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः। वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत्। ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां। कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम्। स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः। न तेषां भौमया पीडा स्वल्पापि भवति क्वचित्। अङ्गारकमहाभाग भगवन् भक्तवत्सल। त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः। भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः। तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा। तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतं। महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्रम्। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च। नमो रक्षः पुरीदाह कारिणे वज्रधारिणे। जानकी हृदयत्राण कारिणे करुणात्मने। सीताविरहतप्तस्य श्रीरामस्य प्रियाय च। नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ। नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः। नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च। नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः। अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च। नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते। स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे। श्रीमङ्गल हनुमद्देवार्पणमस्तु।
अथ श्री मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्री मंगल स्तोत्र। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अंगारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा
तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतां महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्र।
मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा अथ श्री हनुमत स्तोत्र नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु अथ श्रीमङ्गल स्तोत्र मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः
पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्माविरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अङ्गारकमहाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु। अथ श्रीमङ्गल स्तोत्र। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः
स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धरासुतं महतीं श्रियमाप्नोति ह्यपरो धनदो युवा अथ श्री हनुमत स्तोत्र नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु अथ श्रीमङ्गल स्तोत्र मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मा विरोधकः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः वृष्टेः कर्तापहर्ता च सर्वकामफलप्रदः एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रमवाप्नुयात् धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभां कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहम् स्तोत्रमङ्गारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमया पीडा स्वल्पापि भवति क्वचित् अंगारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय ऋणरोगादिदारिद्र्यं ये चान्येह्यपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात् विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वसत्त्वेन ग्रहराजो महाबलः पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः
ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः एभिर्द्वादशभिः श्लोकैर्यः स्तौति च धराश्रुतं महतीं श्रियमाप्नोति ह्यः परो धनदो युवा। अथ श्री हनुमत स्तोत्र। नमः श्रीरामभक्ताय अक्षविध्वंसनाय च नमो रक्षः पुरीदाह कारिणे वज्रधारिणे जानकी हृदयत्राण कारिणे करुणात्मने सीताविरहतप्तस्य श्रीरामस्य प्रियाय च नमोऽस्तु ते महावीर रक्षास्मान्मज्जतः क्षितौ नमो ब्रह्मण्यदेवाय वायुपुत्राय ते नमः नमोऽस्तु रामभक्ताय गोब्राह्मणहिताय च नमोऽस्तु रुद्ररूपाय कृष्णवक्त्राय ते नमः अञ्जनीसूनवे नित्यं सर्वव्याधिहराय च नागयज्ञोपवीताय प्रबलाय नमोऽस्तु ते स्वयं समुद्रतीर्णाय सेतुबन्धनकारिणे श्रीमङ्गल हनुमद्देवार्पणमस्तु।